नमस्कार सर्वेभ्य। सयाजी वैभव सार्वजनिक पुस्तकालयेन आयोजिते मम प्रिय पुस्तक वार्ताया संस्कृत संभाषणे भवतां सर्वेषां स्वागतं कृत्वा प्रसन्नता वर्तते। अस्माकम् अहोभाग्य अस्ति संस्कृत भाषायां शृणोति वदति इति अस्माकम् अहोभाग्य अस्ति। इति भवति सयाजी वह वधवः जामातारम वधवः नयंती लग्न મંડપે યદા નયંતી। આપણે ત્યાં પ્રથા છે ને, જમાઈને આમંત્રણ આપીને લઈ જાય છે, એ રીતે તદા જામાતારમ લગ્ન મંડપે આકર્ષંતી તદેવ પ્રતિભાતિ એવમ એવમ ભાષઃ તત્ર વદતિ। તર્हि ભાષ અત્ર વદતિ ભાષેન કિમપि પરિવર્તનાनि કાनि કાनि પરિवर्तनानि अत्र कृतानि। महाभारते तत्र व्यासः अस्ति, अस्मिन् नाटके व्यासः तत्र अस्ति, किन्तु तदनन्तरं त्रयः भटाः त्रयः सैनिकाः अपि तत्र आगच्छन्ति। प्रातिभाषिक प्रतिगच्छति, नान्दीश्लोकं भवति, नान्दीश्लोक अनन्तरे त्रयः भटाः त्रयः सैनिकाः तत्र आगच्छन्ति। तत्र त्रयः सैनिकाः आगत्वा किं चिन्तयन्ति, किं वर्णनं करोति, ते अपि वर्णनं करोति युद्धस्य महाविनाशः। युद्धेन किम् अभवत्, युद्धेन के कतिपयानि बालकानि अनाथाः भवन्ति, युद्धेन कतिपयानि राजानि स्वर्गे गतानि, युद्धेन तत्र किं रक्तस्य रञ्जितं सर्वं रणप्रदेशम् अभवत्, युद्धेन किं युद्धेन तत्र रक्तस्य प्रवाहः वहति, रक्तनद्याः तत्र वहन्ति एव प्रतिभाति। युद्धस्य विभीषिका एव युद्धं यज्ञाग्नि इव प्रतिभाति। तत्र यज्ञाग्नि इव युद्धं, युद्धे राजाः स्व आत्मानम् आहुतिरूपेण समर्पयन्ति एव प्रतिभाति। एवमेवं युद्धस्य बहु जुगुप्सितं, बहु भयानकं, बहु विनाशकं चित्रं भाषेण तत्र चित्रितं। चतुर्वाक्यानि श्लोकानि तत्र लघु कठिनानि अस्ति तत्र श्लोकाः। तदनन्तरं त्रयः भटाः त्रयः सैनिकाः परस्परं वार्तालापं कुर्वन्ति। वार्तालाप अनन्तरे तत्र तुमूलं नादं भवति। तुमूलं नादं भवति, ते त्रयः सैनिकाः आश्चर्यान्विताः भवन्ति, किमर्थम् अत्र अधुना तुमूलः नाद, कथम् एषः नाद कुतः आगतः। तदा ते नादं प्रति गच्छति। नादं प्रति गच्छति, तत्र दृश्यते किं, तत्र भीमः सुयोधनस्य युद्धम् अभवत्, पुनः प्रारम्भ। भीमः सुयोधनस्य युद्धस्य प्रारम्भ अभवत्। भीमः सुयोधन गदायुद्धं द्वन्द्वयुद्धं कुर्वन्ति। गदायुद्धे किं भवति, प्रारम्भे दुर्योधन तु सुयोधन महाआयतवक्षाः, दुर्योधनस्य वक्षाः महाआयतवक्षाः महाभुजाः, क्षत्रियः एव दुर्योधन, स क्षत्रिय हस्ते गदा गृहीत्वा भीम उपरि प्रहारं कुर्वन्ति। यदा गगने घनाः यादृशाः घनाः परस्परं युद्धं करोति, तादृशम् एव तुमूलं नादं तत्र भवति। युद्धे एवमेवं भीम वृकोदरस्य युद्धं भवति। वृकोदर पतितं सुयोधन वृकोदरस्य युद्धम् अभवत्। युद्धे किम् अभवत्, युद्धे दुर्योधन गदा प्रहारं करोति, गदा प्रहारं करोति, तदा किम् अभवत्, तदा भीमः भूमौ पतति। भूमौ पतति भीम। एतद् दृष्ट्वा युधिष्ठिरः चिन्तामग्नः अभवत्।
अर्जुन बाणं प्रति स्वप्रतिबद्ध भवति, अहम अधुना गच्छामि, अहम दुर्योधनं मारयामि, एवं चिन्तित्वा अर्जुन एव सन्नद्धः अभवत्। अनन्तरं बलराम एव हर्षितः भवति। किमर्थं बलराम हर्षितः भवति? दुर्योधन बलरामस्य शिष्यः अस्ति। गदायुद्धं दुर्योधन बलराम समीपे एव शिक्षितवान् आसीत्। तो तदा बलराम अत्यन्तः हर्षितः, किन्तु कृष्णः अपि चिन्तितः अभवत्। कैवर्तक केशव, कृष्णस्य किं लीला तत्र? कृष्ण तदा किं करोति? तदा कृष्ण भीमं प्रति पश्यति। भीमः कृष्णस्य नयनोः मिलितौ। तदा कृष्णः जङ्घाम् उपरि किमपि सङ्केतं करोति। तत् सङ्केतं भीमः ज्ञास्यति। तुरन्त एव क्षणे एव भीमः अपि ज्ञास्यति। भीम किं करोति? गदायुद्धस्य नियमानि परित्यज्य स्वगदां गृहीत्वा दुर्योधनस्य उरो उपरि, जङ्घाम् उपरि भयङ्करं प्रहारम् अकरोत्। यदा दुर्योधनस्य, वयं सर्वे जानामः किमर्थं दुर्योधनस्य जङ्घाम् उपरि प्रहारं करोति भीमः। तो भीमः यदा दुर्योधनस्य जङ्घाम् उपरि प्रहारं करोति, तदा किम् अभवत्? तदा दुर्योधन अपतत्, भूमौ अपतत्, रक्तरञ्जितः तस्य शरीरः अभवत्, मस्तकस्य मुकुटः भूमौ उपरि पतितः, दुर्योधन अपि पतितः। सः चलितुं न शक्नोति। सः स्वशरीरं कर्षणं करोति, स्वरक्षणं कर्तुं सः प्रयत्नं करोति। किन्तु भीमस्य दुर्योधनस्य तस्य अत्रत्वा भाषस्य कार्यं प्रारम्भः। अत्र पर्यन्तं महाभारतस्य कथा एव अस्ति। भीमेन दुर्योधनस्य जङ्घाम् उपरि प्रहारम् अकरोत्, दुर्योधन तत्र अपतत्। अनन्तरं यद् लिखितं तद् भाषस्य कुशलता अस्ति। तत्र भाषेन किं, तत्र यदा दुर्योधन तत्र अपतत्, तदेव बलरामः अत्यन्त क्रोधितः अभवत्। किमर्थं क्रोधितः अभवत्? बलराम जानाति यत् युद्धस्य नियमस्य भङ्गम् अस्ति अत्र एव। क्षत्रिय युद्धे नियमस्य भङ्गं न करोति। तदर्थम् अपि अत्र युद्धस्य नियमं भङ्ग किमर्थं? बलराम बहु क्रोधितः अभवत्, रक्तनेत्र अभवत् बलराम दुर्योधनस्य समीपम् आगतवान्। दुर्योधनम् उक्तवान्, अहं जानामि एषः कार्यः तु भीमेन युद्धस्य नियमानि भङ्गानि अकृतानि, तर्हि अहम् अधुना एव गत्वा मम हलेन भीमं मारयामि, पातयामि च। एवं बलराम वदति। तदा दुर्योधन वदति, अधुना दुर्योधन सुयोधन अभवत्। तदा दुर्योधन वदति, गुरुदेव अत्र भीमस्य न कोऽपि दोषः। भवान् किं ज्ञास्यति यद् भीमेन मां पातयामः? न भीमेन न अहं पातितः। अहं तु पातितः कृष्णेन, भवतः भ्रातृ एव अस्य कारणस्य। भीमस्य गदायां प्रविष्टा कृष्णेन एव मां पातितं, न तु भीमेन। भीम तु साधने एव मात्र अस्ति, किन्तु अस्य मुख्यकर्ता तु अस्ति कृष्णः। कृष्णस्य कारणेन एव एवम् अभवत्। तर्हि किमर्थं भवान् तत्र गत्वा भीमं मारिष्यति? न मारेत्। एवं अधुना तदा सुयोधन वदति, एषः तु मम कर्मफलम्, अहम् एव इच्छामि युद्धं, मया न सन्धि कृता, तदर्थम् एषः मम कर्मस्य फल अहम् एव अधुना प्रापयामि।
तदर्थम अहम न इच्छामि भवान मर्शयतु भवान क्षमां करोतु। दुर्योधन वदति भवान भीमं क्षमा करोतु। अहम न इच्छामि अहम पश्यामि अधुना भवान एव पश्यतु अत्र युद्धस्य महाभयानक विनाश किं भवान न ज्ञातुं शक्नोति किं भवान न जानाति युद्धेन किम् अभवत् कति बालकाः अनाथाः भवन्ति एतत् सर्वस्य कारणं किं कः अहमेव येषां सर्वेषां बालकानाम् अनाथानाम् अभवन् तेषां सर्वाणां कारणम् अहमेव तर्हि अहमेव इच्छामि भवान् न गच्छतु भीमं न मारयतु। अनन्तरं भीमः तत्र बलराम सुयोधनस्य वार्तालापं चलति तदेव तत्र किमपि नादम् अभवत् कुत्र अस्ति मे पुत्र देहि मे नाद हे पुत्र क्वासि त्वं दुर्योधनस्य पतनम् एतत् समाचारं कुत्रं स्पर्शं तु राजद्वारे धृतराष्ट्र गान्धारी पौरवी मालवी एवं च दुर्योधनस्य पुत्र अस्ति दुर्जय तत्र सर्वे समाचारं प्राप्त्वा कुत्र आगच्छन्ति ते सर्वे आगच्छन्ति रणमैदाने तत्र रणमैदाने आगत्वा ते दुर्योधनं चिन्तयति दुर्योधनम् अन्वीक्षति दुर्योधनं कुत्र अस्ति दुर्योधनं मम पुत्र देहि मे पुत्र नादं प्रतिवचनं देहि मे प्रतिवचनं मे हे पुत्र तथा धृतराष्ट्र अस्ति धृतराष्ट्र दुर्योधनस्य अन्वीक्षति शोधयित्वा चिन्तयति किं मम 100 पुत्राणि मृतानि तदा मया न चिन्तितम् अहम् अनाथः अभवम् किन्तु मम दुर्योधनस्य पतनेन अहं चिन्तयामि अहम् अनाथः अभवत् कः मम श्राद्धं करिष्यति यदा आगामी वर्षे यदा अहं मरिष्यामि तदा मम श्राद्धस्य क्रिया कः करिष्यति कः आगच्छति तत्र कः कर्तुं निवापाञ्जलि संस्कृत में निवापाञ्जलि कः दास्यति मां धृतराष्ट्र चिन्तयति धृतराष्ट्र वदति अहं विना नयनहो न अंध किन्तु दुर्योधनस्य पतनेन अहम् अंधं भवामि अधुना अहम् अंधं भवामि एवं दुर्योधनस्य पतनस्य समाचारं प्राप्त्वा धृतराष्ट्र एव पतित धृतराष्ट्र एव अत्यंत दुखितः अभवत् ते रणमैदाने चलतः दुर्योधनस्य अन्वेषणार्थं ते सर्वे जनाः रणमैदाने अग्रे गच्छन्ति तत्र ते सर्वे किम् अधुना पश्यन्ति अधुना ते सर्वे रक्तनद्याः त्रुटितानि अंगानि पक्षी गृधाः कर्षयन्ति शरीराणि मृतानि नरपात्राणि तेषां शरीराणि पश्यन्ति एवं सर्वं दृष्ट्वा ते सर्वे कथम एव मार्गम् अन्विष्य अग्रे चलति ते सर्वे कोलाहलेन भीमम् आवाहयति पुत्र कुत्र असि पुत्र आगच्छतु पुत्र मम समीपे आगच्छतु तदा तत्र दुर्योधन दुर्जयस्य संवादम् अति करुणम् अति अद्भुतम् अत्यंत यदा अहम् अपठितम् आसीत् तदेव मम मानसे सचित्रम् अधुना एव अस्ति एव वयं चिन्तितुं शक्नुमः वयं कल्पना कर्तुं शक्नुमः अत्र दुर्योधनः पतितम् आसीत् तत्र तस्य लघु बालकः 5-6 वर्षस्य बालकः तत्र आगच्छति सः पश्यति मम पितुः भूमौ अपतत् मम पितुस्य अंगानि रक्तरञ्जितानि सः किमपि कृत्वा अपि उत्थितुं न शक्नोति तत्र दुर्योधनस्य माता पिता तत्र अस्ति तदापि तदापि दुर्योधनः उत्थित्वा तेषां चरणस्पर्शं न कर्तुं शक्नोमि तदा दुर्योधन मनसि अत्यंत दुखितः अभवत् चिन्तयति किं मया कृतम्
अहम अद्य अपंग यथार्थम अपंगम भवामि यद अहम माता पितृचरणयोः वंदनम अपि न कर्तुं शक्नोमि एष एव मम कर्मस्य फल एव। दुर्योधनस्य समीपे दुर्जयः दुर्योधनस्य पुत्र तत्र गच्छति। गत्वा सः वदति तातः अहम तव अंके उपविशतुम इच्छामि। अंके खोळाમાં હું તમારા ખોળામાં બેસવા માટે ઈચ્છું છું। તદા દુર્યોધન આયરોનિક જેને કહેવાય ઇંગ્લિશમાં તે તદા દુર્યોધન વદતિ ગચ્છ પુત્ર વૃકોદરમ બ્રૂહિ। ગચ્છ પુત્ર વૃકોદરમ બ્રૂહિ। સમજી આખો પ્રસંગ બહુ સરસ છે। કહે છે કે પિતાજી મારે તમારા ખોળામાં બેસવું છે। ત્યારે દુર્જયને દુર્યોધન કહે છે કે જા બેટા ભીમને કહે। વી કેન અન્ડરસ્ટેન્ડ વોટ આ આયરની ઇઝ ધેર। જા બેટા ભીમને જઈને કે ગચ્છ પુત્ર दुर्योधन वृकोदरम ब्रूहि। वृकोदर एव नाम किमर्थम? वृक શિયાળ જેને કહેવાય વૃક ઇવ ઉદર યસ્ય સહ વૃકોદર એટલે ભીમને માટે સ્પેશિયલી નામ છે વૃકોદર। તો ગચ્છ પુત્ર વૃકોદરમ બ્રૂહિ તદા વયમ યદા નાટકમ પઠામઃ તદા તસ્ય અનુભવમ कर्तुं शक्नुमः। अधुना वक्तव्येन न तस्य अनुभवं कर्तुं शक्नुमः प्राप्तुं शक्नुमः। यदा वयं तत्र पठामः पूर्णचित्रं पठामः तदा वयम् अनुभवामि यत् किमर्थम् उर्मिवेला तत्र अस्ति, किमर्थं प्रेमालापः अस्ति। एक पक्षे अस्ति पिता, सः न किमपि कर्तुं शक्नोति। किमर्थं? तस्य अंके तस्य पुत्र उपविशतुम् इच्छति। तदर्थं स तथापि स न केनापि प्रकारेण पुत्रं स्व अंके गृहीतुं शक्नोति। एक पितुः मृदनं तत्र वयं पश्यतुं शक्नोति। पितुः स्वपुत्रं यदा अंके न गृहीतुं शक्नोति तदा किमर्थं दुःखितं भवति सः तत्र वयं पश्यतुं शक्नोति। दुर्जयं वदति दुर्योधन बेटा अधुना एषः तव आसनः न अस्ति। दुर्जय तो लघु बाल, स न जानाति किमर्थं मम तात एवमेवं वदति। अधुना एषः आसनं भवन्तः न सन्ति। तदा दुर्जय पृच्छति भवान् कुत्र गच्छति वा? भवान् कुत्र गच्छति वा? किमर्थम् एषः मम आसनम् अधुना एव न भविष्यति? भवान् कुत्र गच्छति? तदा दुर्योधन वदति मम शतभातृसमीपे गच्छामि। मम शतं भातॄणां समीपे अहं गच्छामि। दुर्जय तु लघुबाल, स न ज्ञातुं शक्नोति मम पिता किं वदति, किमर्थं सः वदति एषः आसनः भवन्तः न सन्ति, भवान् अद्य एव न अत्र उपविशतुं शक्नोति, अहं मम भातु समीपे गच्छामि। दुर्जय तु न ज्ञातुं शक्नोति। अत्र वयं पश्यतुं शक्नोमि लागणी प्रेम जे अस्ति એક પિતા અને પુત્રનું જે મિલન છે અને પિતા અને પુત્રની જે લાગણીઓ છે। પિતુઃ પુત્રોઃ સંવાદમ યદા વયમ પઠામઃ વયમ અપી સાત્ર ભવિતું શક્નોમઃ યદા વયમ તત્ર પઠામઃ। તદનन्तरं दुर्योधनस्य वार्तालापम् अभवत्। दुर्जय किमपि प्रकारेण दुर्योधनस्य समीपे तस्य अंके गच्छतुम् इच्छामि, किन्तु दुर्योधन न तं गृहीतुं शक्नोति। दुर्योधन मनसि बहु दुःखितम् अभवति। तदनन्तरं दुर्योधन गान्धार्याः संवादम् अपि मम मनसि तदेव एव अंकितम् अस्ति। तस्मिन् एव वाक्ये अस्ति अन्यासामपि जात्यां त्वमेव जननी भव। एवमेव वाक्ये अस्ति। दुर्योधन गान्धारी तत्र आगच्छति। गान्धारी वदति पुत्र किमर्थं भवान् अत्र एव पतितं? एतत् किम् अभवत्? भवान् किम् अस्माकं गृहीत्वा गच्छति? भवान् किम् अस्माभिः दूरं गच्छति वा? किं वयम् अधुना किं करिष्यति? किं भविष्यति अस्माकं? दुर्योधन तदा वदति माता अहं बहु भाग्यशाली अस्मि यत् भवती मम माता एव। भवती एव मम माता अस्ति। एतद् मम भाग्यम् अस्ति।
भवत्या एव कृपा प्रसादेन अहम सुयोधनं भवतु शक्नोमि एतद् न शक्यं भवत्याः विना। दुर्योधनम् अत्र मातृऋणं प्रदर्शयति। दुर्योधन वदति मम एका इच्छा अस्ति माता। गान्धारी वदति सा का इच्छा? तदा दुर्योधन वदति अन्यास्याम् अपि जात्यां यदि मया किमपि पुण्यानि कृतानि, यानि कानि पुण्यानि मया कृतानि, तर्हि मम एक एव इच्छा अन्यास्याम् अपि जात्यां त्वमेव जननी भव। यदि अहं पुनर्जन्मं गृहीत्वा आगच्छामि तदा अहम् एव इच्छामि भवती एव मम माता भवति। एवमेवं मम इच्छा अस्ति। अस्य डायलॉग, अस्य संवादस्य मम हृदये बहुवर्षेभ्यः अंकितानि सन्ति। तथा एव अहं पाठितमस्ति। अधुना एव अहं स्मरामि अन्यस्याम् अपि जात्यां त्वमेव जननी भव। अधुना एव अहं। तदा गान्धारीं सः वदति माता शोकं न करोतु। किमर्थं शोकं करोति? अहं सुयोधन अस्मि, अहं न दुर्योधन। अहं पीठं दर्शयित्वा न गच्छामि। अहं तु रणे सम्मुखं युद्धं कृत्वा एव गच्छामि। यदा अहं स्वर्गे गच्छामि तर्हि मम तु किमपि चिन्ता नास्ति। किमर्थम्? अहं पलायनं न करोमि। मया पलायनं न कृतं, मया तु युद्धं कृतं। मया तु यत् कृतं मम स्वाभिमानं प्राप्त्वा मया कृतम्। एवमेवं दुर्योधन वदति। दुर्योधन गान्धार्याः संवादं माता पुत्रः संवादम् अस्ति। अद्यापि अस्मिन् एव काले सम्बन्धाः कटुतानि सन्ति। माता पुत्रयोः सम्बन्धे य गेप् अन्तरं आगच्छन्ति, दिने दिने प्रतिवर्धते। तत्र दुर्योधनस्य अस्य पात्रम् अस्माकं निर्देशं करोति। माता पुत्रयोः वयं दुर्योधनं वदामः, तस्य गुणा वयं न जानामः। अहं तु अस्माकं बालकान् एवं पाठयामि दुर्योधन बहु दुष्ट आसीत्, दुर्योधन दुष्ट आसीत्। किन्तु वयम् एवं पाठयितुं शक्नुमः दुर्योधन सुयोधन अस्ति। सः मातृचरणे नमस्कारं कृत्वा एवं वदति माता यदि मया यानि कानि पुण्यानि कृतानि तर्हि आगामी जन्मे पुनर्जन्मे त्वमेव मम जननी भवतु। एवमेवं दुर्योधन वदति। सः दुर्योधनस्य ग्रेट्नेस्, सः दुर्योधनस्य महानता अस्ति। एतद् एव शिक्षयितुं शक्नुमः। दुर्योधनस्य पात्रस्य समीपे वयम् एतम् एव ज्ञातुं शक्नुमः। दुर्योधनस्य समीपे अनन्तरं तस्य द्वयोः पत्न्योः मालवी पौरवी च आगच्छति। मालवी पौरवी आगच्छति। दुर्योधनं तेषां वदति त्वमेव रुदनं न करोतु। अहं तु युद्धे मम जीवनं समर्पयामि। अहं पलायनं न करोमि। अहम् एव युद्धे मृत्युं प्राप्नोमि। सः वीरगति क्षत्रियस्य एव धर्मः अस्ति। अहं क्षत्रिय एव अस्मि। सो भवती किमर्थं रुदनं करोति? रुदनं मा करोतु। मम गत्वा अहं यदा अत्रत्वा गच्छामि तदनन्तरं त्वं सर्वे जनाः युधिष्ठिरं मानं ददातु। युधिष्ठिरस्य कुन्ती मातुः चरणं स्पर्शं करोतु। तेषाम् आज्ञायाः पालनं करोतु। एवमेवं दुर्योधनं केषां वदति? तस्योः पत्न्योः वदति दुर्योधनं। तदनन्तरं तत्र मित्रस्य संवादः अत्यन्तसुन्दरम् अस्ति। दुर्योधनस्य जीवने यदा वयं पश्यामः मित्रप्रेम अद्भुतम् अस्ति। दुर्योधनस्य मित्रः अस्ति कर्ण। दुर्योधनस्य मित्रता पश्यतु। कर्ण जानाति एव अहं कुमार्गे अस्मि। दुर्योधनस्य पक्ष कुमार्ग अस्ति। मम पतनं मम मरणम् अस्ति एव। तदर्थम् अपि कर्ण दुर्योधनस्य मार्गं न अत्यजत्। अपरं मित्रम् अस्ति दुर्योधनस्य
अश्वत्थामा द्रोणपुत्र अश्वत्थामा तत्र आगच्छति, तत्र सहसा आगच्छति, सः पश्यति दुर्योधन भूमौ अपतत्, दुर्योधनस्य जङ्घायां रुधिरं प्रसूतं, दुर्योधनं न वक्तुं न चलितुं शक्नोति। दुर्योधनस्य एषादृशः दृष्ट्वा अश्वत्थामा अपि बहु दुःखितम् अभवत्। सः अत्यन्त क्रोधित अभवत्। सः वदति अहम् अधुना एव गच्छामि, पाण्डवानां नाशं करोमि एव। सन्तप्तके युद्धे अहं गच्छामि, पाण्डवानां नाशम् अहम् एव करोमि। सः दुर्योधनम् आवहयत्, दुर्जयम् आवहयति, बाल आगच्छतु, अहं तव राज्याभिषेकं करोमि, अत्र एव अहं तव राज्याभिषेकं करोमि, अधुना एव भवान् एव अस्माकं राजा, दुर्योधनस्य अनन्तरं दुर्जय एव अस्माकं राजा भविष्यति। एवं अश्वत्थामा तत्र वदति भवान् अहं त्वां तव राज्याभिषेकं करोमि, अनन्तरं तव एव अस्माकं राजा भविष्यति। किन्तु तदैव दुर्योधनं किं वदति, अश्वत्थामा मा एवं करोतु। दुर्योधनं वदति, दुर्जय बेटा वत्स आगच्छतु, मम वाक्यं शृणोतु, युधिष्ठिरे एव तात भवति अधुना तव तात कः भविष्यति अधुना एव, युधिष्ठिर। माता कुन्तीं गत्वा प्रणामं करोतु, तस्य आज्ञां स्वीकारयतु, यदा ते अस्माकं श्राद्धं करिष्यति तदा त्वमपि तत्र गच्छतु, त्वमपि निवापाञ्जलि अस्माकं ददातु, एषा एव मम इच्छा। युद्धम् अभवत्, यत् किमपि अभवत्, अत्र मम या दशा अस्ति तस्य कारणम् अहम् एव अस्मि, न वृकोदरः न अन्य कोऽपि जनः। तदा अश्वत्थामा अपि तत्र एव वदति, एषः कार्यं तु कृष्णस्य एव अस्ति, कृष्णेन एव एतत् कृतं, न भीमेन कृतं, किन्तु कृष्णेन एव कृतं। बलरामः अपि तत्र बहु क्रोधितः अस्ति। बलराम वदति, बलराम अपि क्रोधितः, किन्तु बलरामस्य भ्राता कृष्ण। तर्हि बलराम क्रोधेन तत्रतः पलायनं करोति, तत्रतः गच्छति, पुनर्गच्छति। दुर्योधनस्य दशा दृष्ट्वा अश्वत्थामा बहु क्रोधितः भूत्वा तत्रतः गच्छति। स निर्धारं करोति, अहम् अद्य रात्रौ एव पाण्डवानां विनाशं करिष्यति। दुर्योधनं तेषां सर्वेषां वारयति, दुर्योधनं तेषां सर्वेषां वदति, एषः कार्यं तु मम कार्याणां परिणाम एव अद्य अहं प्राप्नोमि, न अस्य कार्ये, अस्मिन् कार्ये न कोऽपि जनस्य दोषः, एषः मम एव दोषः। सुतो अहं सर्वेषां विनतिं करोमि, अहं सर्वेषां नमस्कारं करोति, अहं सर्वेषां वदामि, भवान् मा गच्छतु, मा द्वेषं गृहीतु, द्वेष एव अस्य युद्धस्य कारणं। युद्धस्य महाविभीषिका, युद्धस्य विनाश बहु भयङ्कर अस्ति। अहम् एव पश्यामि युद्धस्य किं प्रभावः, तर्हि अहं सर्वेषां वारयामि, मा युद्धं करोतु। तत्रस्थ बलराम गच्छति, तत्रस्थ अश्वत्थामा गच्छति, दुर्जय गान्धारी एव तत्रस्थ गच्छति। दुर्योधन तदा मृत्युं प्राप्नोति। अत्र एकाङ्की समाप्तं भवति, किन्तु अस्मिन् एकाङ्क्याः कथा तु बहु प्राचीना, बहु पुरातना, बहु प्रचलिता। महाभारतस्य कथा बहु प्रचलिता कथा। कथा तु बहु प्रचलिता आसीत्, कथायां नूतनानि किमपि नास्ति, किन्तु पात्रस्य परिचयं, पात्रस्य गुणानि प्रस्तुतानि ये भाषेण कृतं तद् नूतनम् अस्ति। अद्य अस्मिन् समये किमर्थं मया एतत् नाटकं चयनं अकृतं, तर्हि अहं वदामि, एकः तु मातापुत्रयोः प्रेम। अस्माकम् आधुनिककाले वयं मोबैलस्य समीपे गच्छामः, किन्तु बालकस्य समीपेन दूरं गच्छामः।
यदा भवती माता कार्यं करोति गृहे तर्हि माता किं करोति मोबाइलं दत्वा बालकं सः कार्यम् अग्रे भवति बालकः तु मोबाइलस्य समीपे गच्छति एतेन किं भवति बालकः माता पुत्रयोः प्रेम जस्ट वयं चिन्तयितुं शक्नोमि यत् दुर्योधन कुपात्र अस्ति तर्हि तस्य मातुः प्रेमः पश्यतु मातुः प्रेमः अद्भुतं सत्ति यदि अन्याश्यम जात्यां त्वमेव जननी भव આ વાક્ય તો મારા મનમાં વર્ષોથી અંકિત થયેલું છે અન્યશ્યમ જાત્યામ ત્વમેવ જનની ભવ અન્યસ્મ્યમ જન્મે જન્મની ત્વમેવ મમામ અપરમ પ્રસંગમ અસ્તિ પુત્રઃ પિતુઃ પ્રેમ પુત્રઃ પિતુઃ પ્રેમ अस्माकं पिता अस्माकं विकासार्थं किं किं न कृतं वयं सर्वे जानामः अद्य अहम् अत्र एव अस्मि तत्र पृष्ठभागे मम पिता अस्ति मम माता अस्ति तेषां प्रयत्नेन अहम् अत्र एव अस्मि यदा तेषां प्रयत्नः न आसीत् तर्हि अहम् अत्र सर्वेषां समीपं वक्तुं न शक्नोमि तर्हि किं अद्य एतद् नाटकं किं वदति पितुः पुत्रयोः प्रेमः अपरम् अत्यन्त अमूल्यं चित्रं किम् अस्ति दुर्जयस्य बालिष्ता दुर्जयस्य चाइल्डिशनेस જેને કહેવાય બાલિષ્તા સહ એ લઘુ બાલકः 5-7 વર્ષस्य बालकः सः स्वपितृं पृच्छति भवान् कुत्र गच्छति वा किमर्थम् एषः आसनं मम अद्य न भवन्ति जस्ट वी कैन थिंक આપણે જોઈ શકીએ વયમ चिन्तयितुं शक्नुमः पितुः मृत्युं समीपे अपतत् तत्र 5-6 वर्षस्य बालकः तत्र उपविश्य सः पश्यति स्वः पितुं मृत्युं मुखं गन्तुं पश्यति तदा किम् अभवत् मया 6 मासपूर्वे एतदेव प्रसङ्गम् अपश्यत् एकः 3 वर्षस्य बालकस्य पिता आत्महत्या कृतवान् तदा मया दृष्टं सः बालकः न जानाति मम पिता कुत्र गच्छति किमर्थं ये 4 जनाः तं स्कन्धे गृहीत्वा कुत्र गच्छन्ति किमर्थं करोति तदा एव अहं दुर्जयं स्मरामि दुर्जयं 5-6 वर्षस्य बालकः लघुबालकः सः न जानाति मृत्युं किमर्थं मृत्युः भवति कः मृत्युं प्राप्नोति एषः भवान् कुत्र गच्छति सः एतद् अपि न जानाति अपरं प्रसङ्गम् अपरं अमूल्यं रत्नम् अस्ति मित्रयोः प्रसङ्गः मम तु बहु रोचते दुर्योधन भले वयं चिन्तामः सः दुष्ट अस्ति किन्तु तस्य मित्रता पश्यतु यः मित्र तस्य कारणार्थे मरणमेव प्रत्युद्यत कीदृशी मित्रता अद्य एव मित्रता भवति वा अद्य तु मित्र न अहं कार्ये अस्ति भवान् चिकित्सालये अस्ति अहं न आगन्तुं शक्नोमि किमर्थं मम तु बहु कार्यम् अस्ति अहं न गन्तुं शक्नोमि तत्र अद्य पश्यतु कर्ण अश्वत्थामा ये जनाः अस्ति ते दुर्योधनस्य कारणे मृत्युं अप्राप्नोत् तदर्थं ते स्वमित्रतां न परित्यजन्ति अन्यः परं गुरुशिष्ययोः संवादः गुरुशिष्ययोः प्रेम दुर्योधन कीदृशः शिष्यः आसीत् वयं सम्यक् पश्यतुं शक्नोति यदा गुरु तस्य कारणे तस्य दुश्मनानां शत्रूणां मारयितुम् उद्युतः अभवत् तस्य कारणं किम् अस्ति दुर्योधनशिष्यस्तु सम्यक् शिष्यः आसीत् तदनन्तरं तु बलराम एवं चिन्तितवान् कि अहं गत्वा भीमं मारयामि यदा दुर्योधन सुशिष्य नासीत् तदा बलराम किमर्थम् एतत् करोति तर्हि वयं भाष्यस्य दृष्ट्या यदा पश्यामः तदा दुर्योधनस्य पात्रे ये गुणाः सन्ति ते पश्यतुं शक्नुमः तदर्थं भाष्यस्य दुर्योधन नास्ति भाष्यस्य दुर्योधन सुयोधन अस्ति सब्लिमेशन ऑफ विलन कैरेक्टर इज द શું કહેવાય ક્વોલિટી ઓફ ભાસ એ ભાસની ક્વોલિટી રહી છે ધન્યવાદ बहु सम्यक् नाटकम् अस्ति बहु मह्यं तु बहु रोचते लघुकथा किन्तु कथायां मूल्यानि बहु सन्ति कथायाम्
અદ્યત્વે આધુનિક કાલે પ્રવર્તમાન કાલે અસ્માકમ આચરણેન વયમ દુર્યોધન સુયોધનમ કર્તુમ શક્નુમઃ એષ અસ્માકમ ઉત્તરદાયિત્વમ વયમ કીદૃશ દુર્યોધનમ નયામઃ આગામી પેઢી સમીપે અહમ કીદૃશ દુર્યોધનમ નયતુમ શક્નુમઃ વયમ સુયોધનમ નયતુમ શક્નુમઃ યદા વયમ ઈચ્છામઃ દુર્યોધન સુયોધનમ ભવતુમ શક્નોતિ તદા વયમ અસ્માકમ બાલકે દુર્યોધનસ્ય માતૃપ્રેમ દુર્યોધનસ્ય પિતૃપ્રેમ દુર્યોધનસ્ય મિત્રપ્રેમ દુર્યોધનસ્ય ગુરુપ્રેમ દુર્યોધનસ્ય પુત્રપ્રેમ વહનમ કર્તુમ શક્નોમિ ઇતિ મમ આશા. ધન્યવાદ. ખૂબ જ સરળ અને રોચક શૈલીમાં એમણે જે વાતો કરી, એક નવો સંદેશ જે એક આપણા ચાલી રહેલી પ્રણાલીથી આગળ જઈને આપણને એક નવો રસ્તો બતાવ્યો, એક નવો દૃષ્ટિકોણ આપ્યો. ખૂબ જ સરસ. જેમ એમની સરળ પ્રવાહી શૈલી હતી એમ જ સંસ્કૃત ભાષા પણ સરળ જ છે એવું એમણે સાબિત કરી દીધું. હવે પ્રશ્ન માટે મંચ ખુલ્લું છે, તમે પ્રશ્ન પૂછી શકો છો. પ્રશ્નમ કર્તુમ શક્નોતિ આંગ્લભાષાયા ગુર્જર ભાષાયા યા સંસ્કૃતે વા વદતુ શક્નોતિ. પંચભાષાયાં કાર્ય કર્તુમ શક્નોમિ. ગુજરાતી, મરાઠી, હિન્દી, ઇંગ્લિશ ये कोऽपि जनाः किं कोऽपि भाषायां किमपि प्रष्टुम् इच्छति. હા, એટલે તમે આને લઈને કંઈક પૂરક વાત હોય એ પણ કરી શકો. તમને એનાથી વિશેષ કંઈક જાણવાની જિજ્ઞાસા હોય તો એ પણ તમે પૂછી શકો. મહાભારત સબ્જેક્ટ જ એક બહુ ખૂબ જ વિશાળ વિષય વસ્તુ છે અને ફક્ત જે પ્રસંગની વાત કરી એ જ પ્રસંગને લઈને આપણે વાત કરીએ તો પણ ઘણી જ વિશાળતા એમાં જોવા મળે છે. અને જેમ આપણે એમને સાંભળ્યા અત્યારે તો એક બીજો જ નવો ચીલો શરૂ થઈ જાય. એટલે આપણે આગળ સંબંધ પર્વ અઠવાડિયું ઉજવીએ એવી રીતની આપણી જે પ્રણાલી તેમાં એક બીજો મણકો ઉમેરાયો. સંબંધોને લઈને વાતો થઈ. ખરેખર આજના સમયમાં સંબંધોને લઈને બોલવું, વિચારવું અને વર્તવું બહુ કપરી પ્રક્રિયા છે. જ્યારે હું પણ અહીંયા બોલું છું તો મને મારા પગ અને હાથ બંને ધ્રુજે છે કે ક્યાં હું 2-5% જેટલું પણ જીવું છું ખરી એમ. માતા માટે ઘણું બધું બોલાય છે અને લખાય છે, પણ માતા સાથેનો સંબંધ એક ઉક્તિ, એક વાક્ય, એક જે એમણે વારંવાર એમના વક્તવ્યમાં વર્ણવી છે. સંસ્કૃત ભાષા થોડું આપણા સૌનું ઇનિશિએશન થાય એટલા માટે ઊભી થઈ છું કે આટલું બધું મ્યુઝિકલ રીતે અમે સાંભળીએ છીએ, પણ આજે આમ એક પણ વાક્ય એવું નથી રહ્યું કે અમને ન સમજ પડ્યું. અને બીજી વાત એ કે તમને ત્યારે આંખમાં આંસુ આવ્યા છે. અમારા આજે બી થોડા હવે બી હૃદયભીના આજે ચોક્કસ થયા છે. એ આપણી સફળતા છે. બસની તો ખરી જ ખરી, પણ આપણે જેવું બહુ મ્યુઝિકલ રીતે આ ભાષા જાય એટલે કાનને અને હૃદયને બી પેલું શાતા મળે ને એવી આ ભાષા છે. આપણે થોડા ડરથી કદાચ એનાથી દૂર રહીએ. હું પોતે સંભાષણ વર્ગમાં બહુ આવી નથી, પણ
કામગીરી થાય જ છે ને હમણાં થોડી સ્થગિત થઈ આપણી પ્રવૃત્તિ છે તો એને વેગ આપવા માટે અમને તમારા સહકારની ખૂબ ખૂબ જરૂર છે. એટલે અમે હવે તમને છોડીશું નહીં. એટલે આપણા લાઇબ્રેરી થકી આ કાર્યક્રમો આપણે ચોક્કસ જ ચલાવીશું અને સૌ સાથે મળીને આપણે આ સંસ્કૃતના પ્રસાર માટેના કાર્યક્રમો ચોક્કસ કરતા રહીશું. અને આ એક બહુ મોટું પુષઅપ છે તમારો આ વાર્તાલાપે આ ફરીવાર આપણે કાર્યક્રમો શરૂ કરવા માટેની બહુ શુભારંભ કહી શકીએ એવો સાબિત થશે એવું આપણે માનીએ. તો ચોક્કસ આપણે ફરીવાર અભિનંદન. જેને જે એ સમયની એજ્યુકેશન પેટર્ન જ એવી હતી કે જે માણસ જેમાં એક્સપર્ટ હોય એ માણસને એ ગુરુ જોઈને ગુરુ તે સમયે જોતા વિદ્યાર્થીમાં કઈ ખાસિયત છે અને વિદ્યાર્થીની એ ખાસિયત જોઈને અર્જુનને ધનુર્વિદ્યા શીખવી તો ભીમને ગદા વિદ્યા શીખવી છે. એટલે એમના ગુરુ એ જ છે. આ 5 જ મેસેજ મેં ઓલરેડી કહી દીધા. હા
માતા જો પુત્ર અને પિતાનો પ્રેમ છે, અદ્ભુત પ્રેમ છે. દુર્યોધન, અને જેને દુર્યોધન આપણે કહીએ છીએ ને, તે ખરેખર સુયોધન દેખાડ્યો છે. કોઈ ગુરુ પોતાના શિષ્યને માટે મારવા મરવા ક્યારે તૈયાર થઈ જાય? આપણા શિક્ષકો આપણા માટે મારવા મરવા નથી તૈયાર થઈ ગયા ને. આપણે કદાચ એટલા બેસ્ટ વિદ્યાર્થીઓ ના પણ હોઈએ, બરાબર? તો દુર્યોધનને જ્યારે યુદ્ધમાં પડેલો જોયો તો ત્યારે પેલા બલરામને એમ થાય કે હું અત્યારે જ એને પાંડવોનો નાશ કરી નાખું. એટલે એ કેવા કક્ષાનો વિદ્યાર્થી હશે. એટલે એક વિદ્યાર્થી બેસ્ટ બનવું જોઈએ એ બતાવે છે, પિતા બેસ્ટ બનવું જોઈએ એ બતાવે છે, મિત્ર બેસ્ટ બનવું જોઈએ એ બતાવે છે, માણસ એક બેસ્ટ બનવું જોઈએ. દુર્યોધન અહીંયા ખરાબ નથી. દુર્યોધન પોતે કરેલા કર્મોનો પ્રાયશ્ચિત ભોગવે છે. એ કોને? અશ્વત્થામાને ના પાડે છે, એ બલરામને ના પાડે છે. એ કહે છે કે કંઈ હવે યુદ્ધમાં રહ્યું નથી, જે થયું તે થઈ ગયું, પતી ગયું. એના પર કચકચ કરીને કરશું શું? એકવાર જે પતી ગયું, મારી ભૂલોનું મેં કરી દીધી ભૂલ કરવી ખોટું નથી, પણ ભૂલને સ્વીકારીને સુધરવું જરૂરી છે ને. તો દુર્યોધને એ શીખવે છે કે ઓકે, ભૂલ તો થઈ ગઈ, પણ એને સુધારવી જરૂરી છે. એટલે હવે કંઈ યુદ્ધમાં કરવાની જરૂર નથી, અને મને જે મળ્યું છે તે તો મેં કર્યું છે, તેનું જ રિઝલ્ટ મળ્યું છે. એટલે દુર્યોધન એક માણસ તરીકે આપણને સારો દેખાય છે અહીંયા મારી દ્રષ્ટિએ તો. અને મને, હું ભણતો હતો ને તે દિવસથી મારા મગજમાં આ શ્લોક મેં આજે નથી યાદ કર્યો, આ મને તે દિવસનો યાદ છે. યદિ મયા પુણ્યકૃતમ અન્યસ્યમપી જાત્યામ ત્વમેવ જનની ભવ. જો મેં જરા પણ કંઈક સારા કામ કર્યા હશે ને તો આવતા જન્મમાં તું જ મારી માં થતી. આ મને ત્યારથી યાદ છે. લગભગ આજે મારી નોકરીના 15 વર્ષ થઈ ગયા, અને તેના બીજા 3 વર્ષ પહેલા, 18-20 વર્ષ પહેલાથી મને આ મારા મગજમાં એ વાક્ય એમને એમ જ છપાયેલું છે. અન્યસ્યમપી જાત્યામ ત્વમેવ જનની ભવ. એક પિતા તરીકે પોતાની માતા સાથેનો એનો કેવું એમ અદ્ભુત સંબંધ હશે, મારા મગજમાં એ ત્યારથી છપાયેલો છે. એટલે આ 5 વાતો છે. એક સારો મિત્ર બની શકાય, એક સારો પુત્ર બની શકાય, સારા પિતા બની શકાય, સારા દુશ્મન પણ બની શકાય, કે જે દુશ્મનને માફ કરી શકે છે, દુશ્મનને માફ કરવાની ત્રેવડ રાખે છે, એક સારો દુશ્મન બની શકે. એટલે દુર્યોધન આપણને આ મેસેજીસ આપે છે. મારી દ્રષ્ટિએ આ મારી સમજ પ્રમાણેના મેસેજીસ છે. પર્સન ટુ પર્સન વેરી હોઈ શકે, આ મારી સમજ છે. થેન્ક યુ. રત્ન કલાકાર
એકચ્યુઅલી આ તો શું શ્રી કૃષ્ણ અર્પણમસ્તુ, મારું તો કંઈ છે જ નહીં. બધું સંસ્કૃતિ અને માતા ભારતીનું જ છે. હું તો જસ્ટ માધ્યમ હતો અને મેં મારા માધ્યમથી મારું બેસ્ટ આપવાની કોશિશ કરી. ક્યાંક ક્યાંક મારી ત્રુટીઓ રહી ગઈ છે, બટ આઈ વિલ રિમૂવ ધીમે ધીમે. અને થેન્ક યુ જયુભાઈ, કે જયુભાઈએ મને માતા સરસ્વતી અને માતા સંસ્કૃતિની સેવા કરવાનો આ મોકો આપ્યો. હૃદયથી આભાર. થેન્ક યુ. પણ મને હજી એટલી સંસ્કૃત આવડતું નથી